गंगा बाह पथत्रयं प्रतिसुविदः वेदत्रयो त्रिशूलः संध्यायां प्रियतयोति सह रतिदुता शुभमङ्गलः गौरी श्री कुलदेवतः सुलभः भूमि सुपर्णः शुभा सावित्री जो सरस्वती जो सुहासुरवि सप्तव्रता स्वाहा जम्बवती रुक्मः अग्निः ओषत्नः मेळः तम्भो निधानं पुनः पुरा कुर्वन्तुना वाल्मीकि सनकः सनन्दः मुनिः व्यासो वसिष्ठः गङ्गाधरः मन्दाता भरतः पुनश्च सगरः दण्डादिपे पुण्यधर्मसुता ददाति नौषधः लक्ष्मी